इदम् ते नातपस्काय भक्ताय कदाचन न चाशुश्रूषवेवाच्यम् न च मां योऽभ्यसूयते इदं ते न अतपस्काय न अभक्ताय न च अशुश्रूषवे वाच्यं न च मां यः अभ्यसूयतिकायस्काभ क्ताय कदाचना न भक्ताय कदाचना न च वाच्यम् न च वाच्यम् न च मायोभ्यसूयते न च मायोऽभ्यसूयते इदं तेन तपस्काय न भक्ताय कदाचना इदन्तेन

इदं तेना तपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाचन च माय्योऽभ्यसूयति इदं तेनातपस्काय न भक्ताय कदाचन न च शुश्रूषवे वाचन्न च मायोऽभ्यसूयति